श्री विश्वकर्म कृत सूर्याष्टोत्तर नाम स्तोत्रम। भरद्वाज उवाच यह स्तुतो नाम अभिस्तेन सविता विश्वकर्मणा तान्यहम स्तोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वश्यामि सर्व पापहराणि ते। आदित्यः सविता सूर्यः खगः पूषागवस्तिमान् तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्र शम्भुस्तिमिरनाशनः अंशुमानशुमाली च तमोघ्रतेजसामिदिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः। हरिर्विश्वो महातेजा सर्वरत्न प्रभाकर अंशुमाली तिमिरः ऋग्यजुषसाम्भावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेषु गोपितः श्रीमान् भूतज्ञ कलेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशु प्रदर्दनः धर्मरश्मिः पतंगश्च विशालो विश्वसंस्तुतः दुर्विज्ञेय गतिः सूरस् तेजोर्राशिमया यशः भ्राजिष्णु ज्योतिषामीशो विजिष्णु विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशि प्रभाकरः आदित्यो विश्वद्रगः यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरुद्धृतः तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः शयः वेदगर्भो विभुर्वीरः शान्तः सावित्रीवल्लभः धेयो विश्वेश्वरो भ्राता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्नि दिवाकरः। एतस्तु नामभिः सूर्येन स्तुस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमीमारोप्य मामृत्र मण्डलं मम सातय। त्वद्बुद्धिस्त्वं मया ज्ञात मेव मोषणं समव्रजेत् इत्युक्तो विश्वकर्मा च तथा सकृतवान् द्विज। शान्तोक्षणः सविता तस्य दुहितु विश्वकर्मणः संज्ञाश्च भवदिप्र भानुतष्ट्वारमब्रवीत् तव्यास्मादिस्तुतोऽहं वै नाम्नाष्टशतेन च वरं वरणीव तस्मात् त्वं वरदोऽहं तवानघ। इत्युक्तो भानुनाशोऽत् विश्वकर्मा ब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे। एतस्तु नामभिरिस्त्वां नरः तोष्यति नित्यशः तस्य पापशयं देव कुरु भक्त्यस्य भास्कर तेनैव मुक्तो दिनकरत्तथेति तवष्टारमुक्त्वा विरराम भास्कर। संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य हरद्वाजुवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं स्तोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वश्यामि सर्व पापहराणि ते। आदित्यः सविता सूर्यः खगः पूषागवस्तिमान् तिमिरोन्मथनः शम्भुस् तष्टवा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्र शम्भुस्तिमिरनाशनः अंशुमानशुमाली च तमोघ्रतेजसामिदिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः। हरिर्विश्वो महातेजा सर्वरत्न प्रभाकर अंशुमाली तिमिरः ऋग्यजुषसाम्भावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेषु गोपितः श्रीमान् भूतज्ञ कलेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः
शुद्धो विरोचन केशी सहस्रांशु प्रतर्दन धर्मरश्मिः पतंगश्च विशालो विश्वसंस्तुतः दुर्विज्ञेय गतिः सूरस् तेजोरासीमया यशः भ्राजिष्णु ज्योतिषामीशो विजिष्णु विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशि प्रभाकरः आदित्यो विश्वद्रगः यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरुद्धृतः तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः शयः वेदगर्भो विभुर्वीरः शान्तः सावित्रीवल्लभः धेयो विश्वेश्वरो भ्राता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्नि दिवाकरः एतस्तु नामभिः सूर्येन स्तुस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमीमारोप्य मामृत्र मण्डलं मम सातय त्वद्बुद्धिस्त्वं मया ज्ञात मेव मोषणं समव्रजेत् इत्युक्तो विश्वकर्मा च तथा सकृतवान् द्विज शान्तोक्षणः सविता तस्य दुहितु विश्वकर्मणः संज्ञाश्च भवदिप्र भानुतष्ट्वारमब्रवीत् तव्यास्मादिस्तुतोऽहं वै नाम्नाष्टशतेन च वरं वरणीव तस्मात् त्वं वरदोऽहं तवानघ इत्युक्तो भानुनासोऽत् विश्वकर्मा ब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतस्तु नामभिरिस्त्वां नरः तोष्यति नित्यशः तस्य पापशयं देव कुरु भक्त्यस्य भास्कर तेनैव मुक्तो दिनकरतथेति तवष्टारमुक्त्वा विरराम भास्कर संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य भरद्वाजुवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं स्तोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वश्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् तिमिरोन मथनः शम्भुस् तष्टवा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्र शम्भुस्तिमिरनाशनः अंशुमानशुमाली च तमोघ्रतेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हरिर्विश्वो महातेजा सर्वरत्नप्रभाकर अंशुमाली तिमिरः ऋग्यजुषसाम्भावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेषु गोपितः श्रीमान् भूतज्ञकलेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशु प्रतर्दनः धर्मरश्मिः पतंगश्च विशालो विश्वसंस्तुतः दुर्विज्ञेय गतिः सूरस् तेजोरासीमया यशः भ्राजिष्णु ज्योतिषामीशो विजिष्णु विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशि प्रभाकरः आदित्यो विश्वद्रगः यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरुद्धृतः तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः शयः वेदगर्भो विभुर्वीरः शान्तः सावित्रीवल्लभः धेयो विश्वेश्वरो भ्राता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्नि दिवाकरः एतस्तु नामभिः सूर्येन स्तुस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमीमारोप्य मामृत्र मण्डलं मम सातय त्वद्बुद्धिस्त्वं मया ज्ञात मेव मोषणं समव्रजेत् इत्युक्तो विश्वकर्मा च
तथा सकृतवान् द्विज शान्तोक्षणः सविता तस्य दुहितु विश्वकर्मणः संज्ञाश्च भवदिप्र भानुतष्ट्वारमब्रवीत् तव्यास्मादिस्तुतोऽहं वै नाम्नाष्टशतेन च वरं वरणीव तस्मात् त्वं वरदोऽहं तवानघ इत्युक्तो भानुना सोऽत् विश्वकर्मा ब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतस्तु नामभिरिस्त्वां नरः तोष्यति नित्यशः तस्य पापशयं देव कुरु भक्त्यस्य भास्कर तेनैव मुक्तो दिनकरतथेति तवष्टारमुक्त्वा विरराम भास्कर संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य भरद्वाजुवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं स्तोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वश्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्र शम्भुस्तिमिरनाशनः अंशुमानशुमाली च तमोग्रतेजसामिधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हरिर्विश्वो महातेजा सर्वरत्नप्रभाकर अंशुमाली तिमिरः ऋग्यजुषसाम्भावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेषु गोपितः श्रीमान् भूतज्ञकलेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशु प्रदर्दनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञै गतिः सूरस्तेजोर्राशिमया यशः भ्राजिष्णु ज्योतिषामीशो विजिष्णु विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशि प्रभाकरः आदित्यो विश्वद्रगः यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरुद्धृतक् तरिणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः शयः वेदगर्भो विभुर्वीरः शान्तः सावित्रीवल्लभः धेयो विश्वेश्वरो भ्राता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निदिवाकरः एतस्तु नामभिः सूर्येन स्तुस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमीमारोप्य मामृत्र मण्डलं मम सातय त्वद्बुद्धिस्त्वं मया ज्ञात् मेव मोषणं समव्रजेत् इत्युक्तो विश्वकर्मा च तथा सकृतवान् द्विज शान्तोक्षणः सविता तस्य दुहितु विश्वकर्मणः संज्ञाश्च भवदिप्र भानुतष्ट्वारमब्रवीत् तव्यास्मादिस्तुतोऽहं वै नाम्नाष्टशतेन च वरं वरणीव तस्मात् त्वं वरदोऽहं तवानघ इत्युक्तो भानुना सोऽत् विश्वकर्मा ब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतस्तु नामभिरिस्त्वां नरः तोष्यति नित्यशः तस्य पापशयं देव कुरु भक्त्यस्य भास्कर तेनैव मुक्तो दिनकरतथेति तवष्टारमुक्त्वा विरराम भास्कर संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य भरद्वाजुवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं स्तोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वश्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड आशुगः
हिरण्यगर्भः कपिलस् तपनो भास्करो रविः अग्निगर्भोदिते पुत्र शम्भुस्तिमिरनाशनः अंशुमानशुमाली च तमोग्रतेजसामिदिः आतपी मंडली मृत्युः कपिलः सर्वतापनः हरिर्विश्वो महातेजा सर्वरत्नप्रभाकर अंशुमाली तिमिरः ऋग्यजुषसाम्भावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेषु गोपितः श्रीमान् भूतज्ञ कलेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशु प्रदर्दनः धर्मरश्मिः पतंगश्च विशालो विश्वसंस्तुतः दुर्विज्ञेय गतिः सूरस् तेजोराशिमया यशः भ्राजिष्णु ज्योतिषामीशो विजिष्णु विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशि प्रभाकरः आदित्यो विश्वद्रगः यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरुद्धृतः तरिणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः शयः वेदगर्भो विभुर्वीरः शान्तः सावित्रीवल्लभः धेयो विश्वेश्वरो भ्राता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निदिवाकरः एतस्तु नामभिः सूर्येन स्तुस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमीमारोप्य मामृत्र मण्डलं मम सातय त्वद्बुद्धिस्त्वं मया ज्ञात् मेव मोषणं समव्रजेत् इत्युक्तो विश्वकर्मा च तथा सकृतवान् द्विज शान्तोक्षणः सविता तस्य दुहितु विश्वकर्मणः संज्ञाश्च भवदिप्र भानुतष्ट्वारमब्रवीत् तव्यास्मादिस्तुतोऽहं वै नाम्नाष्टशतेन च वरं वरणीव तस्मात् त्वं वरदोऽहं तवानघ इत्युक्तो भानुनाशोऽत् विश्वकर्मा ब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतस्तु नामभिरिस्त्वां नरः तोष्यति नित्यशः तस्य पापशयं देव कुरु भक्त्यस्य भास्कर तेनैव मुक्तो दिनकरतथेति तवष्टारमुक्त्वा विरराम भास्कर संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य हरद्वाजुवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं स्तोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यस्तुतो विश्वकर्मणा सविता तानि वश्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषागवस्तिमान् तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्र शम्भुस्तिमिरनाशनः अंशुमानशुमाली च तमोग्रतेजसामिदिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हरिर्विश्वो महातेजा सर्वरत्नप्रभाकर अंशुमाली तिमिरः ऋग्यजुषसाम्भावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेषु गोपितः श्रीमान् भूतज्ञ कलेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशु प्रदर्दनः धर्मरश्मिः पतंगश्च विशालो विश्वसंस्तुतः दुर्विज्ञेय गतिः सूरस् तेजोराशिमया यशः भ्राजिष्णु ज्योतिषामीशो विजिष्णु विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशि प्रभाकरः आदित्यो विश्वद्रगः यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः
कामदः कामरुद्धृतः तरिणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः शयः वेदगर्भो विभुर्वीरः शान्तः सावित्रीवल्लभः धेयो विश्वेश्वरो भ्राता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निदिवाकरः एतस्तु नामभिः सूर्येन स्तुस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमीमारोप्य मामृत्र मण्डलं मम सातय त्वद्बुद्धिस्त्वं मया ज्ञात मेव मोषणं समव्रजेत् इत्युक्तो विश्वकर्मा च तथा सकृतवान् द्विज शान्तोक्षणः सविता तस्य दुहितु विश्वकर्मणः संज्ञाश्चाभवदिप्र भानुतष्ट्वारमब्रवीत् तव्यास्मादिस्तुतोऽहं वै नाम्नाष्टशतेन च वरं वरणीव तस्मात् त्वं वरदोऽहं तवानघ इत्युक्तो भानुनासोऽत् विश्वकर्मा ब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतस्तु नामभिरिस्त्वां नरः तोष्यति नित्यशः तस्य पापशयं देव कुरु भक्त्यस्य भास्कर तेनैव मुक्तो दिनकरतथेति तवष्टारमुक्त्वा विरराम भास्कर संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य हरद्वाजुवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं स्तोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यस्तुतो विश्वकर्मणा सविता तानि वश्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्र शम्भुस्तिमिरनाशनः अंशुमानशुमाली च तमोघ्रतेजसामिदिः आतपीमण्डली मृत्युः कपिलः सर्वतापनः हरिर्विश्वो महातेजा सर्वरत्नप्रभाकर अंशुमालीतिमिरः ऋग्यजुषसाम्भावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेषु गोपितः श्रीमान् भूतज्ञकलेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशु प्रदर्दनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञै गतिः सूरस्तेजोर्राशिमयायशः भ्राजिष्णु ज्योतिषामीशो विजिष्णु विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशि प्रभाकरः आदित्यो विश्वदृगः यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरुद्धृतः तरिणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः शयः वेदगर्भो विभुर्वीरः शान्तः सावित्रीवल्लभः धेयो विश्वेश्वरो भ्राता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निदिवाकरः एतस्तु नामभिः सूर्येन स्तुस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमीमारोप्य मामृत्र मण्डलं मम सातय त्वद्बुद्धिस्त्वं मया ज्ञात मेव मोषणं समव्रजेत् इत्युक्तो विश्वकर्मा च तथा सकृतवान् द्विज शान्तोक्षणः सविता तस्य दुहितु विश्वकर्मणः संज्ञाश्चाभवदिप्र भानुतष्ट्वारमब्रवीत् तव्यास्मादिस्तुतोऽहं वै नाम्नाष्टशतेन च वरं वरणीव तस्मात् त्वं वरदोऽहं तवानघ इत्युक्तो भानुनासोऽत् विश्वकर्मा ब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतस्तु नामभिरिस्त्वां नरः तोष्यति नित्यशः तस्य पापशयं देव कुरु भक्त्यस्य भास्कर।
तेनैव मुक्तो दिनकर तथेति तवष्टार मुक्त्वा विदराम भास्कर संज्ञां विसंकां रविमंडल स्थितां कृत्वा जगामाथ रविं प्रसाद्य। भरद्वाजुवाच यह स्तुतो नाम भिस्तेन सविता विश्वकर्मणा तान्यहम् स्तोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वश्यामि सर्वपापहराणि ते। आदित्यः सविता सूर्यः खगः पूषागवस्तिमान् तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस् तपनो भास्करो रविः अग्निगर्भोदिते पुत्र शम्भुस्तिमिरनाशनः अंशुमानशुमाली च तमोग्रतेजसामिधिः आतपीमण्डली मृत्युः कपिलः सर्वतापनः हरिर्विश्वो महातेजा सर्वरत्नप्रभाकर अंशुमाली तिमिरः ऋग्यजुषसाम्भावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेषु गोपितः श्रीमान् भूतज्ञ कलेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशु प्रतर्दनः धर्मरश्मिः पतंगश्च विशालो विश्वसंस्तुतः दुर्विज्ञै गतिः सूरस् तेजोर्राशिमया यशः भ्राजिष्णु ज्योतिषामीशो विजिष्णु विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशि प्रभाकरः आदित्यो विश्वदृगः यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरुद्धृतः तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः शयः वेदगर्भो विभुर्वीरः शान्तः सावित्रीवल्लभः धेयो विश्वेश्वरो भ्राता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निदिवाकरः। एतस्तु नामभिः सूर्येन स्तुस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमीमारोप्य मामृत्र मण्डल मम सातय त्वद्बुद्धिस्त्वं मया ज्ञात मेव मोषणं समव्रजेत्। इत्युक्तो विश्वकर्मा च तथा सकृतवान् द्विज शान्तोक्षणः सविता तस्य दुहितु विश्वकर्मणः संज्ञाश्च भवदिप्र भानुतष्ट्वारमब्रवीत् तव्यास्मादिस्तुतोऽहं वै नाम्नाष्टशतेन च वरं वरणीव तस्मात् त्वं वरदोऽहं तवानघ। इत्युक्तो भानुनासोऽत् विश्वकर्मा ब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे। एतस्तु नामभिरिस्त्वां नरः तोष्यति नित्यशः तस्य पापशयं देव कुरु भक्त्यस्य भास्कर तेनैव मुक्तो दिनकर तथेति तवष्टार मुक्त्वा विरराम भास्कर संज्ञां विसंकां रविमण्डल स्थितां कृत्वा जगामाथ रविं प्रसाद्य। भरद्वाजुवाच यः स्तुतो नाम भिस्तेन सविता विश्वकर्मणा तान्यहम् स्तोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वश्यामि सर्वपापहराणि ते। आदित्यः सविता सूर्यः खगः पूषागवस्तिमान् तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्र शम्भुस्तिमिरनाशनः अंशुमानशुमाली च तमोग्रतेजसामिधिः आतपीमण्डली मृत्युः कपिलः सर्वतापनः हरिर्विश्वो महातेजा सर्वरत्नप्रभाकर अंशुमाली तिमिरः ऋग्यजुषसाम्भावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेषु गोपितः श्रीमान् भूतज्ञ कलेशनाशनः
अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशु प्रदर्दनः धर्मरश्मिः पतंगश्च विशालो विश्वसंस्तुतः दुर्विज्ञेय गतिः सूरस्तेजोराशिमया यशः भ्राजिष्णु ज्योतिषामीशो विजिष्णु विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशि प्रभाकरः आदित्यो विश्वद्रगः यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरुद्धृतः तरिणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः शयः वेदगर्भो विभुर्वीरः शान्तः सावित्रीवल्लभः धेयो विश्वेश्वरो भ्राता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निदिवाकरः एतस्तु नामभिः सूर्येन स्तुस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमीमारोप्य मामृत्र मण्डलं मम सातय त्वद्बुद्धिस्त्वं मया ज्ञात मेव मोषणं समव्रजेत् इत्युक्तो विश्वकर्मा च तथा सकृतवान् द्विज शान्तोक्षणः सविता तस्य दुहितु विश्वकर्मणः संज्ञाश्च भवदिप्र भानुतष्ट्वारमब्रवीत् तव्यास्मादिस्तुतोऽहं वै नाम्नाष्टशतेन च वरं वरणीव तस्मात् त्वं वरदोऽहं तवानघ इत्युक्तो भानुनासोऽत् विश्वकर्मा ब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतस्तु नामभिरिस्त्वां नरः तोष्यति नित्यशः तस्य पापशयं देव कुरु भक्त्यस्य भास्कर तेनैव मुक्तो दिनकरत्तथेति तवष्टारमुक्त्वा विरराम भास्कर संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य इति श्री नरसिंहपुराणे श्री सूर्यष्टोत्तरसत्नामस्तोत्रं सम्पूर्णम्।